श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। आरभामहे। हाँ पृच्छतु। यस्तनीयः विषयः गृहीतः सर्वैः आम् चिन्तितो वा? आम् अद्य किमस्ति? तमेव कार्यकारणभावं किञ्चित् तामेव व्युत्पत्तिं धर्मितावच्छेदकनिष्ठप्रत्यासत्या परिवर्त्य वदति। इति चेत् तर्हि तद्धर्मावच्छिन्न अभेदसंसर्गावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता संबंधेन शाब्दबोधं प्रति तद्धर्मभेदस्यापि हेतुतायाः स्वीकरणीयतया न घटो घटः इत्यादि स्थले शाब्दबोधापत्तिः। सम्यक्। तर्हि आहत्य किं जातम् एतावता किं प्राप्तम् अस्माभिः तदेकवारं द्रष्टव्यं भवति। अस्माभिः आरब्धम् आसीत् अभेदान्वयबोधश्च विरूपोपस्थितयोरेव इति व्युत्पत्ति उक्ता भट्टाचार्यैः। तर्हि मध्ये आशंका आगता एवं व्युत्पत्ति स्वीकरणस्य फलं किम् इत्युक्तौ तेन घटो घटः दण्डवान् दण्डवान् पाकं पचति इत्यादौ शाब्दबोधः न भवति। अभेदान्वयावगाही बोधो न भवति। तर्हि तत्र प्रश्नः आसीत् आपादकमेव अत्र नास्ति तर्हि कथम् इदम् आपादयितुं शक्यते? नाम एतादृशबोधः क्वचित् प्रसिद्धश्चेत् तस्य सामग्री अपि कल्पनीया। तादृशबोधः एव न प्रसिद्धः तर्हि कुतः एतादृशसामग्री कल्पनीया? एतादृशनियमः किमर्थं कल्पनीयः इति प्रश्ने कृते कुत्र अयं बोधः प्रसिद्ध्यति? द्रव्यं घट इत्यादि स्थले या सामग्री प्रसिद्धा तदेव सामग्र्या घटो घटः इत्यत्रापि शाब्दबोधः आपादयितुं शक्यते। इदानीं तद् आपादयितुं न शक्यते इति प्रश्ने सति एतावान् सर्वोऽपि प्रयासः कृतः। तर्हि धर्मिता तस्मात् तस्मिन्नेव प्रयासे इदमपि सर्वम् आगतं। धर्मितावच्छेदकनिष्ठप्रत्यासत्या कार्यकारणभावः कल्पनीयः। तर्हि तत्र उपस्थितिमादाय उपस्थितेः सहकारित्वं न भवेत् इत्युक्तौ उपस्थितिमपि धर्मिपर्यन्तं नयामः, धर्मितावच्छेदकपर्यन्तं नयामः। तर्हि तत्र व्यभिचारः इत्युक्तौ व्यभिचारोऽपि वार्यते। एतावत्पर्यन्तम् आगतं। तर्हि इदानीं किं कर्तव्यं? तर्हि अन्यत्र प्रसिद्धः यः बोधः सः अत्र आपादयितुं शक्यते खलु। तर्हि घटो घट इत्यत्र शाब्दबोधः स्यात् इत्युक्तौ तर्हि किं कर्तव्यं? अभेदान्वयबोध किमुच्यते? विरूपोपस्थितयोरेव अभेदान्वयबोधः इति यदुक्तं तदेव इदानीं परिवर्त्य धर्मितावच्छेदकनिष्ठप्रत्यासत्या उच्यते। किं? तद्धर्मावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता सम्बन्धेन
शाब्दबोधं प्रति तद्धर्मभेदस्य कारणत्वम्। पूर्वं किमासीत्? अस्य पङ्क्तेः अर्थः भवता गृहीतः? अहम् एकम् अर्थम् उक्त्वा पुनः एवं विषयं निरूपयामि। एकत्र समन्वयं पश्यतु। द्रव्यं घटः इत्यत्र घटः प्रकारविधिया भासते, द्रव्यं विशेषविधिया भासते, द्रव्यत्वं धर्मितावच्छेदकम्। तर्हि घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन शाब्दबोधः द्रव्यत्वे जायते। तत्र द्रव्यत्वे नाम यस्मिन् धर्मे न शाब्दबोधः जायते द्रव्यत्वे, तस्मिन् धर्मे घटत्वभेदः वर्तते। तद्धर्मपदेन अस्माभिः प्रकारतावच्छेदकधर्मः ग्राह्यः। तर्हि तद्धर्मावच्छिन्न घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता, उभयोः प्रकारतायाम् अन्वयः, तद्धर्मावच्छिन्नत्वस्य अभेदसम्बन्धावच्छिन्नत्वस्य। घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन शाब्दबोधः द्रव्यत्वे जायते। तत्र द्रव्यत्वे घटत्वभेदः वर्तते इति कृत्वा तत्र द्रव्यं घट इत्यत्र शाब्दबोधः जायते। घटो घट इत्यत्र तु तद्धर्मपदेन प्रकारतावच्छेदकं घटत्वं गृहीतम्। घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन शाब्दबोधः कुत्र आपाद्यते? घटत्वे आपाद्यते। तर्हि घटत्वे तद्धर्मभेदो नास्ति, घटत्वभेदो नास्ति, अतः तत्र शाब्दबोधः न जायते। इदं गृहीतम्? आम् आम् सर्वे आम् गृहीतम्? आं महोदय। तर्हि पूर्वं किम् आसीत्? अभेदान्वयबोधः विरूपोपस्थितयोरेव। तर्हि उपस्थितिमादाय किमुच्यते, समवायेन आत्मनिष्ठप्रत्यासत्या कार्यकारणभावमादाय तादृशी व्युत्पत्तिः प्रदर्शिता इति धर्मितावच्छेदकनिष्ठप्रत्यासत्या कार्यकारणभावः स्वीकर्तव्यः। तर्हि इयं व्युत्पत्तिः स्वीकर्तव्या। स एव अर्थः। धर्मितावच्छेदकनिष्ठप्रत्यासत्या विषयं घटित्वा भूमश्चेत् तस्याः व्युत्पत्तेः एव अयम् अर्थः भवति। गृहीतम्? आम् आम् तर्हि तद्धर्मावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन शाब्दबोधं प्रति तद्धर्मभेदस्यापि हेतुतायाः स्वीकरणीयतया न घटो घटः इत्यादि स्थले शाब्दबोधापत्तिः। स घटः इत्यादि वाक्यात् जातित्वादिना घटत्वादि धर्मितावच्छेदककस्य। इदानीं कथमस्ति? स घटः इति वाक्यं घटत्वं जातिः, जातिः स्वरूपतः भासते इति उत्सर्गः अस्ति। क्वचित् जातेः जातित्वेनापि भानं भवति। यथा स घट इत्युक्तौ स किं बोधयितुम् इच्छति? एकम् उदाहरणं पश्यामः। जातिमान् उत्पन्नः इति वाक्यं प्रयुज्य ततः परं केनचित् उक्तं स घटः। कश्चित् जातिमान् उत्पन्नः स घटः। तर्हि अत्र तत्पदेन कस्य ग्रहणं भवेत्? जातिमतः जातिमतः ग्रहणं भवेत्, जातिमतः बोधो भवेत्। तर्हि अत्र जातिमान् घटः, जातित्वेन कस्य भानं? जातेः
जातेः भानं भवति। जातेः भानं घटत्वस्य भानं। घटत्वस्य। तर्हि जातित्वेन घटत्वस्य भानं। अयं बोधः इष्टः, स घटः इति बोधः इष्टः, एवं खलु? आम् आम्। स घट इति वाक्यात् शाब्दबोधः इष्टः, किन्तु भवता या व्युत्पत्तिः कल्पिता तया व्युत्पत्त्या अत्र क्लेशः इदानीं जायते। कथं भवता उक्तं तद्धर्मावच्छिन्न अयमपि अभेदान्वयावगाही बोधः, जातिमति अभेदसम्बन्धेन घटस्य भानम्। एवञ्च घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता जातौ। तर्हि विशेष्यतावच्छेदकता सम्बन्धेन शाब्दबोधः अत्र जातित्वविशिष्टे घटत्वे जायते, किन्तु अत्र घटत्वे घटत्वभेदो नास्ति। गृहीतं सर्वैः? पुनरेकवारं वदामि। जातित्वविशिष्टं घटत्वम् अत्र भासते धर्मितावच्छेदकतया, सः इत्यनेन उपस्थापितः। तर्हि घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता जातित्वविशिष्टघटत्वे, विशेष्यतावच्छेदकता सम्बन्धेन शाब्दबोधः घटत्वे जायते, किन्तु घटत्वे घटत्वभेदो नास्ति। गृहीतम्? आम्। अतः घटत्वभेदो नास्ति इति कृत्वा अत्र शाब्दबोधो न स्यात्। एवं किमुक्तं? स घटः इत्यादि वाक्यात् जातित्वादिना घटत्वादिधर्मितावच्छेदकस्य, घटस्सः इत्यादि वाक्यात् स्वरूपतः घटत्वादिधर्मितावच्छेदकस्य जातित्वादि विशिष्ट घटत्वावच्छिन्न प्रकारता कस्य शाब्दबोधस्य उपपत्तये। द्वितीयम् उदाहरणं किं? घटस्सः इत्यत्र धर्मिविधया घटः भासते, धर्मितावच्छेदकं घटत्वं, तच्च स्वरूपतः धर्मितावच्छेदकम्। सः इत्यनेन जातित्वविशिष्ट जातिमान् घटः भासते। तर्हि विपरीतं, घटस्सः घट इति यथा आसीत् इदानीं घटस्सः इति वर्तते। तर्हि प्रकारतावच्छेदिका भवति जातिः घटत्वरूपा। तर्हि तत्पदेन अस्माभिः जातिः गृहीता, घटत्वं गृहीतं। तर्हि जात्यवच्छिन्न अत्र सः जातिमान् प्रकारः, प्रकारता जातिमती, प्रकारतावच्छेदिका जातिः। तर्हि जात्यवच्छिन्न नाम घटत्वावच्छिन्न प्रकारता निरूपित, यद्यपि इदं तत्पदमस्ति, तत्पदं बुद्धिस्थपरामर्शि, अतः जातिपदेन अन्या काचित् जातिर्न भासेत, घटत्वमेव भासेत। अतः जात्यवच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता सम्बन्धेन शाब्दोधः घटत्वे जायते, किन्तु अत्र घटत्वभेदः घटत्वे नास्ति इति कृत्वा अत्र शाब्दबोधो न भवति। न भवति। न स्यात्। आम् तदेव। इदमेव श्रुतं मया परीक्षितं। मया मम विश्वासः आसीत् भवन्तः न भवति इत्येव ब्रूयुः। शाब्दबोधो न स्यात्। अत्र शाब्दबोधः भवति किन्तु न स्यात्। गृहीतं? सौरवेण गृहीतं वा? आम् गृहीतम्। किं गृहीतम्? अत्र शाब्दबोधः भवति, परन्तु तत्र शाब्दबोधः न स्यात्। कुतः न स्यात्? यतोहि अत्र घटत्वभेदः घटत्वे नास्ति। एवं
तर्हि तदेव उच्यते घटस्सा इत्यादि वाक्यात् स्वरूपतः घटत्वाय धर्मितावच्छेदकस्य जातित्वादि विशिष्ट घटत्वावच्छिन्न प्रकारताकस्य शाब्दबोधस्य उपपत्तये विशेष विशेष्यत्व प्रकारत्वयोः अवच्छेदकत्वे निरवच्छिन्नत्वेन विशेषणीये। तर्हि किं कर्तव्यं? घटो इदं द्रष्टव्यम्। आम्, अत्र कश्चन सन्देहः अस्ति। भवद्भिरुक्तं नाम कश्चन जातिमान् उत्पन्नः हा, ततः परं सः घटः इति एतादृशः बोधः जायते। न न न, अधुना जातिमान् वाक्यं प्रयुक्तम्। आमां कश्चन जातिमान् उत्पन्नः ततः परं सः घटः इति। अधुना यावता सः घटः इति न प्रयुक्तं तावत्पर्यन्तं सः घटः इति न प्रयुक्तं तावत्पर्यन्तं तत्पदः परामृष्टः सः जातिमत्वावच्छिन्नः एव खलु, न तु घटत्वावच्छिन्नः। एकवारं भवतां प्रश्नं पुनः वदतु। आदौ जातिमान् कश्चन जातिमान् उत्पन्नः इति अभवत्, ततः परं सः घटः इति वाक्यं प्रयुक्तं। परन्तु यावता सः घटः इति न प्रयुक्तं, नाम सः घटः इति न प्रयुक्तं, घटत्वावच्छिन्नम् इति न प्रयुक्तं, तावत्पर्यन्तं तत्पदेन परामृष्टः जातिमत्वावच्छिन्नः एव खलु। एवमस्ति। सर्वनाम्नां बुद्धिस्थपरामर्शित्वम् इति वर्तते नियमः। इदानीं तत्पदं वर्तते, सा इति तत्पदं। भवद्भिः युक्तिवादः पठितो वा? सिलेबस् मध्ये नासीत्। इदं ज्ञायते, तत्पदं बुद्धिस्थं परामृशति इति। तत्पदं बुद्धिस्थं परामृशति। यदि पूर्वं किञ्चित् वाक्यम् अप्रयुज्य भवता यदि केवलं सः इति उच्यते चेत् बोधः न जायते। किञ्चित् वाक्यं प्रयुज्य ततः परं सः इति उच्यते चेत् बोधः जायते। चैत्रः आगतः आसीत्, सः गतः इति यदा प्रयुज्यते तदा सः इत्यत्र तत्पदेन चैत्रस्य बोधो जायते। किमपि अनुक्त्वा साक्षात् सः गतः इति उच्यते चेत् श्रोतुः प्रश्नः अवतिष्ठते, कः सः भोः, कः गतः? तस्य आकाङ्क्षा न शाम्यति। अतः किमुच्यते? तत्पदं बुद्धिस्थं परामर्शति। नाम मया चैत्र आगतः इति यदा वाक्यं प्रयुक्तं तदा भवतां बुद्धौ चैत्रः तत्काले अस्ति। मम वाक्यात् भवतां चैत्रस्य बोधः पूर्वं जातः अस्ति। ततः परं मया सः गतः इति वाक्यं यदा प्रयुज्यते तदा तत्पदेन चैत्रस्य बोधः जायते। प्रीतम्? परन्तु कश्चन अत्र आदौ कश्चन जातिमान् उत्पन्नः, नाम एवमस्ति, कश्चन आगतः सः चैत्रः इति यदि अस्ति। आमाम्। अधुना सः इति तत्परामृष्टः अधुना किं चैत्रत्वमेव गृह्णाति वा उत कश्चन इति? भवता उक्तं कश्चन आगतः सः चैत्रः इति प्रयुक्तं। सत्यम्। तर्हि सः इत्यनेन आगमनकर्ता बोध्यते। आगमनकर्तृत्वं आगमनकर्ता चैत्रः इति बोधः जायते। सत्यम्। तर्हि जातिमान् कश्चित् जातिमान् उत्पन्नः सः घटः, तर्हि सः इत्यनेन जातिमान् एव बुध्यते। आमां, जातिमान् एव बुध्यते। तर्हि जातिमत्वस्य एव अवच्छेदकत्वं खलु? एवं जातिमत्वस्य जातिमान् विशेष्यः जातिमत्वं नाम जातिरेव। मतुवृत्तरभावप्रत्ययः प्रकृत्यर्थस्य
सम्यक् पृष्टं भवता। एवं चिन्तनीयं। तर्हि अग्रे गच्छामः। आमामाम्। अन्ये गृहीतं सर्वैरपि? आं महोदय। तर्हि आम् महोदय। तर्हि अत्र एवम् आपत्तिर्वर्तते। अतः आपत्तिं वारयितुं किं क्रियते? अत्र अस्माभिः ईषद् भेदः चिन्तनीयः। द्रव्यं घटः इत्यस्मात् नाम यत्र बोधः जायते तं स्थलम् आदाय चिन्तयामः। आपत्तिस्तु अस्माभिः पूर्वं वारिता, घटो घट इत्यत्र आपत्तिर्वारिता। इदानीं यत्र बोधः जायते तं स्थलम् आदाय चिन्तयामः। द्रव्यं घटः इत्यत्र सः घटः अथवा घटः सः इति स्थलयोर्भेदः कः इत्युक्तौ भवन्तः इदं जानन्ति प्रायः सर्वं। द्रव्यं घट इत्यत्र तु अभेदसम्बन्धावच्छिन्न घटत्वावच्छिन्न प्रकारता निरूपति विशेष्यता द्रव्ये अस्ति। विशेष्यतावच्छेदकं द्रव्यत्वं, किन्तु तत् स्वरूपतः अवच्छेदकं भवति। तत्र द्रव्यत्वे विद्यमानाया विशेष्यतावच्छेदकता सा निरवच्छिन्ना। एवं खलु? मह्यम् उत्तरम् अपेक्षितं भो। भवन्तः विलम्बं कुर्वन्ति चेत् न चलति। सही कथा? निरवच्छिन्न कथं तन्मध्ये? तदेव। पश्यतु, अवच्छिन्नत्वं यदस्माभिः अङ्गीक्रियते तत्र भानम् अस्माभिः चिन्तनीयं। पश्यतु, द्रव्यं घटः इति वाक्यं। तत्र द्रव्यं विशेष्यविधिया भासते, तदुपरि द्रव्यत्वं भासते। इदानीं द्रव्यं भासते चेत् द्रव्ये विशेष्यता। तत्र द्रव्ये द्रव्यत्वं भासते, अतः विशेष्यतावच्छेदकं द्रव्यत्वं। किन्तु द्रव्यत्वस्य उपरि पुनः किञ्चित् न भासते। द्रव्यत्वं स्वरूपतः भासते। विशेष्यतावच्छेदकता द्रव्यत्वे भासते तु। एवं द्रव्यत्वे द्रव्यत्वे विशेष्यतावच्छेदकता भासते, किन्तु विशेष्यतावच्छेदकता भासते इति मास्तु, भवति इति स्वीकरोतु। कुतो न इति वक्तव्यम् इत्युक्ते इदं प्रकरणं समाप्य वदामि अनन्तरं। द्रव्यत्वे विशेष्यतावच्छेदकता भवति। तर्हि सा अवच्छेदकता निरवच्छिन्ना इति उच्यते, यतोहि द्रव्यत्वम् अत्र स्वरूपतः भासते। स्वरूपतः भासते इत्युक्तौ द्रव्यत्वस्य उपरि पुनः कश्चित् धर्मः न भासते। द्रव्यं द्रव्यत्वेन भासते, तद्वत् द्रव्यत्वस्य स्वरूपतः भानं, तदुपरि कश्चित् धर्मः न भासते। अत्र द्रव्यत्वस्य अवच्छेदकं पुनः किञ्चित् नास्ति, अतः एतत् निरवच्छिन्नं द्रव्यत्वं। द्रव्यत्वं निर्वच्छिन्नम् इति नोच्यते। द्रव्यत्वनिष्ठाया विशेष्यतावच्छेदकता सा निर्वच्छिन्ना। अस्तु बुद्धम्। द्रव्यं घटः इत्यत्र द्रव्ये विशेष्यता समानाधिकरणः धर्मः द्रव्यत्वम् अत्र भासते, अतः विशेष्यता द्रव्यत्वावच्छिन्ना इति उच्यते अस्माभिः। सर्वत्रापि, अत्र इति न, अन्यत्रापि भूतलं घटवत् इत्यत्र भूतले विशेष्यता, घटे प्रकारता, तर्हि विशेष्यतावच्छेदकं भूतलत्वं। कुतः? विशेष्यता समानाधिकरणं भूतलत्वं तत्र भासते। भूतलत्वे विशेष्यतावच्छेदकता अस्ति, किन्तु भूतलत्वस्य उपरि पुनः कश्चित् धर्मः न भासते, अतः सा विशेष्यतावच्छेदकता निरवच्छिन्ना। एवञ्च द्रव्यं घट इत्यत्र
द्रव्यत्वे विद्यमानाया विशेष्यतावच्छेदकता सा निरवच्छिन्ना भवति। गृहीतम्? आम् आम् गृहीतम्। स घटः इत्यत्र तु या धर्मितावच्छेदकता कुत्र वर्तते? जातिमति। क्षन्तव्या, धर्मिता जातिमति, धर्मितावच्छेदकता जातौ घटत्वे, एवं खलु? आमाम् आम् एवम्। जातौ तत्र जातिः जातित्वेन भासते, घटत्वं जातित्वेन भासते। आम् तर्हि विशेष्यतावच्छेदकता या घटत्वे विद्यमाना सा जातित्वावच्छिन्ना। आम् दृश्यते पुरस्तात्? आमाम् आम् महोदय। भवन्तः भवतां हस्ते यदि पुस्तकं भवति चेत् भवतः चित्रं कर्तुं शक्यते। उपरि घटः, अधस्तात् कश्चित् विशेष्यः, तदुपरि जातिः, तदुपरि जातित्वम्। यदि भवन्तः चित्रं कृत्वा चिन्तयन्ति चेत् स्पष्टं भवति। तर्हि वदामि अग्रे। आम् तर्हि घटनिष्ठ प्रकारता निरूपित विशेष्यतावच्छेदकता जातौ सा च जातित्वावच्छिन्ना। यदत्र अस्माभिः इयं व्युत्पत्तिः प्रदर्शिता तत्र तु द्रव्यत्वनिष्ठा अवच्छेदकता निरवच्छिन्ना आसीत् इति द्वयोर्भेदः वर्तते। इतोपि एकं पश्यतु। स घटः सः इति एकं वाक्यम् इदानीमेव दृष्टम् अस्माभिः। घटः सः इत्यत्र घटः धर्मितावच्छेदकः, धर्मितावच्छेदकता घटत्वे, सा निरवच्छिन्ना, एवं खलु? आम् किन्तु प्रकारांशे सः इत्यनेन जातिमान् उपस्थाप्यते, तर्हि तत्र घटत्वस्य जातित्वेन भानम्। तर्हि प्रकारः जातिमान्, प्रकारता जातिमती, प्रकारतावच्छेदिका जातिः घटत्वरूपा, प्रकारतावच्छेदकता जातौ घटत्वे, प्रकारतावच्छेदकं भवति जातित्वम्। गृहीतम्? क्रमः अयं पुनः एकवारम् उच्यते। अयं क्रमः पुनः एकवारम् उच्यतां महोदय। पश्यतु, प्रकारांशे नाम घटनिष्ठ विशेष्यता निरूपित प्रकारता तत्पदार्थे जातिमति। आम् ते प्रकारः जातिमान्, प्रकारता जातिमती, प्रकारतावच्छेदिका भवति जातिः। इदं गृहीतम्? आम् आम् प्रकारतावच्छेदकता कुत्र? जातित्वे जातौ सैकतेन जातित्वे उच्यते। अयं मलयः किं वदति? जातौ इति वदति। प्रकारः जातिमान्, प्रकारता जातिमती, प्रकारतावच्छेदिका जातिः। तर्हि प्रकारतावच्छेदकता कुत्र भवति? प्रकारतावच्छेदकता जातित्वे अवच्छेदका प्रकारतावच्छेदिका का? जातिः जातिः। तर्हि प्रकारतावच्छेदकता कुत्र? जातौ जातौ
अयं किं वदति मलयः? नास्ति क्लेशः। पुनः एकवारं वदन्तु, नाम मया चित्रितमस्ति किञ्चित्, तत् पुनः एकं संशोधनीयं भवति। हा। प्रकारः कः? अयं क्रमः भवान् पुनः भवान् मम समीपं करोतु। प्रकारः कः? जातिमान्। अत्र जातिमान् भवति। पाठ शृण्वन्तु भवन्तः। अयं पाठः रेकार्ड् क्रियते, तर्हि भवन्तः एवं चिन्तयन्ति वा रेकार्डिङ्ग् अस्ति अनन्तरं पश्यामः? इदानीं पुरस्तात् उपविश्यते चलति। नास्ति खलु? मम एकः मम पाठकाले मम पठनकाले एकः मम सखा आसीत्, सनत्कुमार तस्य नामधेयं। सः तस्य कश्चिदेकः सखा तं गृहे आहूतवान्। भो नीलकण्ठप्रकाशिकायाः चिन्तनमपेक्षते, भवान् चिन्तनं वदतु, अहं किञ्चित् धनं ददामि भवते। सः गतः तस्य गृहे। स तु यः आहूतवान् स तु धनी आसीत्। तर्हि सः स्वकार्यं सर्वं परिसमाप्य भोजनं कृत्वा तस्य गृहं गच्छति। अयं तु किं करोति, एकं टेप् रिकार्डर् भवति, तत् संस्थाप्य समीपे संस्थाप्य चिन्तनार्थम् उपविशति। अयं 5 निमेषं 10 निमेषं यावत् गच्छति चिन्तनं कथयन्, तावत्पर्यन्तं गच्छति। यः आहूतवान् सः उपविश्य निद्रां करोति। अयं चिन्तनं भवति, टेप् रिकार्ड् मध्ये रिकार्ड् भवति। कुतः? तस्य चिन्ता नास्ति। अयं वदतु, अनन्तरम् अहं पश्यामि। एवं नास्ति खलु? नास्ति महोदय। तर्हि किं वर्तते? पश्यतु, जातिमान् घटः विशेष्यः, घटस्य विशेष्यता निरूपितप्रकारता जातिमती। प्रकारतावच्छेदिका भवति जातिः। मलय भवतां कृते वदामि। आमामां प्रकारतावच्छेदिका जातिः अवगतं। जातिः। तर्हि प्रकारतावच्छेदकता कुत्र? जातौ। जातौ। प्रकारतावच्छेदकतावच्छेदकं किम्? जातित्वमिति। जातित्वं भवति। सम्यक् उक्तं भवता। तर्हि अत्र कथं बोधः अस्ति? नाम क्रमेण इदानीं जातित्वप्रभृति आगच्छामि अहं। पश्यन्तु, जातित्वावच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यता निरूपित अवच्छेदकता। जातित्वावच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यतावच्छेदकता कुत्र वर्तते? क्रमम् एकवारं वदतु। इदं पुनः जातित्वावच्छिन्न एकवारं। जातित्वावच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यतावच्छेदकता। जातित्वावच्छिन्न अवच्छेदकता कुत्र अस्ति? अवच्छेदकता जातित्वावच्छिन्न अवच्छेदकता कुत्र अस्ति? जातौ। जातौ। जातौ इति। अवच्छेदकता हाँ
तर्हि अवच्छेदकता निरूपकत्वं कुत्र अस्ति? अवच्छेदकता निरूपिका प्रकारता। अवच्छेदकतायाः प्रकारतायाश्च निरूप्य निरूपकभावः। प्रकारतावच्छेदकता जातौ, अतः अवच्छेदकतायाः निरूपिका भवति प्रकारता। जातित्वावच्छिन्न अवच्छेदकता निरूपिका भवति प्रकारता। प्रकारता, जातिमन्निष्ठ प्रकारता। इदं गृहीतम्? आम्। आम्। तर्हि जातित्वावच्छिन्न अवच्छेदकताक प्रकारता निरूपित विशेष्यता कुत्र वर्तते? पुनर्वदामि, जातित्वावच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यता। घटे। सम्यक्। सौरभ कुत्र अस्ति? घटे। घटे अस्ति। विशेष्यता घटे, विशेष्यतावच्छेदकता कुत्र? घटत्वे। घटत्वे। घटत्वे अस्ति। तर्हि एकवारं सम्पूर्णं वदामि, पश्यतु। एकैकं भवन्तः जानन्ति चेत् सम्यक् भवति। पश्यन्तु, जातित्वावच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यतावच्छेदकता कुत्र आगतम् अस्माभिः? घटत्वे। त्वे। घटत्वे आगतम्। सम्यक्, घटत्वे आगतम्। तर्हि इदानीं सा प्रकारता, इदानीं किं वक्तुम् आरब्धमासीत् मया, सः घटः इत्यत्र तु विशेष्यतावच्छेदकता सावच्छिन्ना, प्रकारतावच्छेदकता निरवच्छिन्ना। सः घटः इत्यत्र, एवं खलु? आम्। सः घटः इत्यत्र विशेष्यतावच्छेदकता जातित्वावच्छिन्ना, प्रकारतावच्छेदकता तु निरवच्छिन्ना। आम्। घटः सः इत्यत्र तु विशेष्यतावच्छेदकता निरवच्छिन्ना। घटत्वे पुनः कश्चित् धर्मः न भासते। घटः सः, घटः विशेषविधया भासते, तर्हि विशेष्यतावच्छेदकता निरवच्छिन्ना, प्रकारतावच्छेदकता जातित्वावच्छिन्ना भवति। आम्। अस्माभिस्तु आम्। तर्हि अस्माभिः यदि सामान्यतः अयं कार्यकारणभावः उच्येत, इदानीं पुनः एकवारं दोषम् आपादयामि। सामान्यतः इति भवता यदि व्युत्पत्तिः कल्प्यते, तद्धर्मावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता सम्बन्धेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम्। तर्हि अत्र शाब्दबोधो न स्यात् इति आपत्तिर्वर्तते। एवं खलु? आमाम्। तर्हि अस्माभिः किं कर्तव्यम्? इयं व्युत्पत्तिः तथा परिष्कर्तव्या येन सः घटः, घटः सः एतादृशबोधः बहिर्भूतो भवेत्। गृहीतम्? आम्। नाम अयं यः नियमः वर्तते, तादृशनियमस्य परिधौ अयं शाब्दबोधः यथा नागच्छेत्, तथा किञ्चित् क्रियते चेत् एतादृशशाब्दबोधः न अस्माकं क्लेशं जनयति। किं कर्तव्यं? भट्टाचार्येण समाधानम् उक्तं,
प्रकारता विशेष्यतावच्छेदकते निरवच्छिन्नत्वेन विशेषणीये विशेषत्व प्रकारत्वयोः अवच्छेदकत्वे निरवच्छिन्नत्वेन विशेषणीये इत्युक्तम्। गृहीतमिदम्? आम् गृहीतम्। तर्हि किं कर्तव्यम्? निरवच्छिन्नत्वेन विशेषण इत्यस्य अर्थः कः? निरवच्छिन्न अवच्छेदकता कप्रकारता निरूपित निरवच्छिन्न विशेष्यतावच्छेदकता संबंधेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम्। इतोपि किञ्चित् परिष्करणीयं भवति, मया कश्चित् अंशः त्यक्तः। निरवच्छिन्न नाम तद्धर्मस्य निवेशः कर्तव्यः। तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकताक प्रकारता निरूपित विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम् इति कल्पनीयम्। पश्यतु, द्रव्यं घट इत्यत्र समन्वयं दर्शयामि। घटत्वनिष्ठाया प्रकारतावच्छेदकता सा निरवच्छिन्ना। तर्हि तद्धर्मनिष्ठ तद्धर्मनिष्ठ घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकताक प्रकारता घटे तादृश प्रकारता निरूपित विशेष्यता निरूपित अवच्छेदकतापि निरवच्छिन्ना दृश्यते। न महोदय, शनैः वदतु। द्रव्यं घटः इत्यत्र द्रव्यं विशेषविधया भासते, घटः प्रकारविधया भासते। तर्हि घटे प्रकारता द्रव्ये विशेष्यता, प्रकारतावच्छेदकं घटत्वं विशेष्यतावच्छेदकं द्रव्यत्वम्। इदं तु स्पष्टम्? आम् स्पष्टम्। तर्हि द्रव्यत्वस्य स्वरूपतः भानं, घटत्वस्यापि स्वरूपतः भानम्। इदं स्पष्टम्? आम् आम् सर्वेषाम्? आम् तर्हि द्रव्यत्वस्य घटत्वस्य स्वरूपतः भानम् इति कृत्वा द्रव्यत्वनिष्ठा या विशेष्यतावच्छेदकता सा निरवच्छिन्ना, घटत्वनिष्ठा या प्रकारतावच्छेदकता सा निरवच्छिन्ना। आम् आम् गृहीतम्? आम् आम् गृहीतम्। तर्हि कथं तत्र कथम् अस्ति पश्यतु। अहं विषयतामादाय वदामि। नाम तद्धर्मनिष्ठ घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपक प्रकारता अस्ति न वा? आम् अस्ति। आम् घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यता द्रव्ये तन्निरूपित अवच्छेदकता द्रव्यत्वे सापि निरवच्छिन्ना। आम् भवतु। तद्धर्मनिष्ठ घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यतावच्छेदकता द्रव्यत्वे सा निरवच्छिन्ना। मलय? आम् तर्हि कथं मया उक्तं सर्वं? तद्धर्मनिष्ठ, इदानीं सम्बन्धं कृत्वा दर्शयामि। निरवच्छिन्न तद्धर्मनिष्ठ अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम्।
अयं कार्यकारणभावः गृहीतः? आं महोदय। द्रव्यं घटः इत्यत्र न घटत्वनिष्ठ न कथम्, एकवारं पुनः कार्यकारणभावं वदामि। तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम् इति कार्यकारणभावः। तर्हि द्रव्यं घट इत्यत्र क्लेशो नास्ति। तत्र एतादृशसम्बन्धेन शाब्दबोधः जायते। किं घटस्सः सः घटः इत्यत्र घटस्सः इत्यत्र पश्यतु, अत्र निरवच्छिन्न घटस्सः न सः घटः इति प्रथमं भट्टाचार्यैः प्रदर्शितं। तर्हि सः घटः इत्यत्र प्रकारता निरवच्छिन्ना, प्रकारतावच्छेदकता निरवच्छिन्ना। तर्हि निरवच्छिन्न घटत्वनिष्ठ अवच्छेदकता निरूपक प्रकारता निरूपित विशेष्यता अवच्छेदकता अत्र निरवच्छिन्ना भवति वा? जातित्वावच्छिन्ना इति भवति। निरवच्छिन्ना तु न भवति, न भवति। न भवति। अस्माभिस्तु किम् उक्तम्? एतादृश विशेष्यता निरूपित निरवच्छिन्नावच्छेदकता संबंधेन यत्र शाब्दबोधः जायते तत्र तद्धर्मभेदः कारणम्। अत्र तु एतादृश विशेष्यतावच्छेदकता निरवच्छिन्ना न भवति, अतः अत्र तद्धर्मभेदस्य कारणता नापेक्षते, तद्धर्मभेदः नापेक्षते। गृहीतं वा? यत्र एतादृश निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधः जायते तत्र तद्धर्मभेदः कारणम्। यत्र तु एतादृश निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधः न जायते तत्र तद्धर्मभेदः न कारणम्। तर्हि अत्र घटत्वस्य जातित्वेन भानं भवति चेदपि प्रकारतावच्छेदकत्वेन घटत्वं भासते चेदपि घटत्वस्य जातेश्च भेदः नास्ति चेदपि अत्र शाब्दबोधः भवितुम् अर्हति। अत्र घटत्वभेदस्य अपेक्षा नास्ति। आम् आम् इदं गृहीतम्? आं गृहीतम्। आम् नाम एतादृश सः घटः घटस्सः इति उभयोर्विधोऽपि बोधः एकत्र दर्शितं खलु, द्वितीयं न दर्शितं मया। पश्यतु, घटस्सः इत्यत्र विशेष्यतावच्छेदकता निरवच्छिन्ना, किन्तु प्रकारतावच्छेदकता तु सावच्छिन्ना, जातित्वावच्छिन्ना। भवता तु सम्बन्धे किं प्रवेशितं? तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपक प्रकारता इति भवता उक्तम्। तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकता प्रकारता निरूपित विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधः इति उक्तम्। तर्हि घटस्सः इत्यत्र तु प्रकारतावच्छेदकता सावच्छिन्ना, निरवच्छिन्ना न भवति। तर्हि एतादृशः शाब्दबोधः सः कार्यतावच्छेदक अनाक्रान्तो भवति। गृहीतं वा? कार्यतावच्छेदक नाम कार्यं किं भवतां? शाब्दबोधः। कार्यतावच्छेदक संबंधः एतादृश निरवच्छिन्न अवच्छेदकता प्रकारता निरूपित निर्वच्छिन्न अवच्छेदकता संबंधः। एतादृश संबंधेन शाब्दबोधः कार्यम्। एतादृश संबंधेन शाब्दबुद्धित्वं कार्यतावच्छेदकम्। तर्हि भवता संबंधः परिष्कृतः। तर्हि एतादृश संबंधेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम् इति कार्यकारणभावः आगतः। यत्र तु एतादृश संबंधेन शाब्दबोधः न जायते
भिन्नसम्बन्धेन शाब्दबोधः जायते तत्र तद्धर्मभेदः न कारणम्। आम् गृहीतम्? आम् आम् महोदय। पठतु पठतु एकवारम्। अहमेव पठामि। पठतु इत्युक्तौ अत्र छात्राः पठन्ति मत्पुरस्तात् तूष्णीं शृणोमि। तद् अभ्यासः वर्तते, सः अभ्यासः अस्ति। स घटः इत्यादि वाक्यात् जातित्वादिना घटत्वादिधर्मितावच्छेदकस्य घटस्सः इत्यादि वाक्यात् स्वरूपतः घटत्वादिधर्मितावच्छेदकस्य जातित्वादि विशिष्ट घटत्वावच्छिन्न प्रकारताकस्य शाब्दबोधस्य च उपपत्तये विशेष्यत्व प्रकारत्वयोः अवच्छेदकत्वे निरवच्छिन्नत्वेन विशेषणीये। गृहीतम्? आम् आम् विशेषणीये। घटो नीलघटः इत्याद्यन्वयबोधस्य प्रामाणिकत्वे अन्यत्र दर्शितरीत्या सोऽप्युपपादनीयः। एवमस्ति। भवता पर्याप्तिः ज्ञायते वा? न ज्ञायते। ज्ञायते। न ज्ञायते खलु? पर्याप्तिसम्बन्धः एव न ज्ञायते। वस्तुतः अत्रैव अग्रे तत् पठनीयमस्ति, न पठितम्। तर्हि अत्र पर्याप्तिसम्बन्धस्य ईषत् चर्चा वर्तते। पर्याप्तिमादाय अयम् उपपादयति। अन्यत्र दर्शितरीत्या सोऽप्युपादनीय इत्युक्तौ पर्याप्तिं निवेश्य अयम् सः बोधः उपपादनीयः। अत्र प्रथमतः पर्याप्तिम् उपपादयामि। पश्यतु, भवता अवच्छेदकता तु ज्ञायते। अवच्छेदकतायां निरूप्य निरूपक भावोऽपि भवता ज्ञायते। तर्हि भवता अयं विषयः सरलतया ज्ञातुं शक्यते। पश्यतु, द्रव्यं घट इति उदाहरणं पश्यामि। घटः प्रकारविधया भासते। प्रकारता घटे प्रकारतावच्छेदकं घटत्वम्। तर्हि सा या अवच्छेदकता सा कुत्र अस्ति? घटत्वे अस्ति। नाम घटत्वे पर्याप्ता अस्ति इति व्यवहारः। इतोपि उदाहरणं दर्शयामि। अन्यत् पश्यतु, वह्निर्नास्ति इति एकः अभावः, महानसी वह्निर्नास्ति इत्यपरः अभावः। द्वयोः भेदः कः? भवान् ब्रूयात् वह्निर्नास्ति इत्यत्र वह्नित्वं प्रतियोगितायाः अवच्छेदकम्, महानसी वह्निर्नास्ति इत्यत्र तु महानसी वह्नित्वम् अवच्छेदकम्। एवं खलु? आम् आम् किन्तु महानसी वह्नित्वमेव खलु? अन्यत् किञ्चित् अस्ति वा? नास्ति नास्ति। तर्हि पुनः द्वयोरभावयोर्मध्ये भेदः कः? तदा एवमुच्यते, वह्निर्नास्ति इत्यभावस्य प्रतियोगी वह्निः प्रतियोगिता वह्नौ प्रतियोगितावच्छेदकं वह्नित्वम्। महानसी वह्निर्नास्ति इत्यत्र प्रतियोगी महानसी वह्निः प्रतियोगिता महानसी वह्नौ प्रतियोगितावच्छेदकं महानसीयत्वं वह्नित्वं च। इदं तु ज्ञायते सर्वैः? आम् तर्हि अत्र महानसी वह्निर्नास्ति इत्यत्र प्रतियोगितावच्छेदकता कुत्र? वह्नित्वे महानसी अस्ति। सम्यक्।
तर्हि प्रतियोगितावच्छेदकता वह्नित्वे महानसीयत्वे वह्निर्नास्ति इत्यत्र प्रतियोगितावच्छेदकता कुत्र? वह्नित्वे। वह्नित्वे। तर्हि इयं या अवच्छेदकता अस्ति सा वह्निर्नास्ति इत्यत्र तु केवलं वह्नित्वे एव पर्याप्ता। महानसी वह्निर्नास्ति इत्यत्र तु महानसीयत्वे वह्नित्वे च पर्याप्ता, उभयत्र पर्याप्ता अस्ति। आम् आम् केवलं नाम केवलं वह्नित्वे अवच्छेदकता नास्ति, केवलं महानसीयत्वेपि अवच्छेदकता नास्ति, उभयत्र अस्ति अवच्छेदकता। अतः इयम् अवच्छेदकता उभयत्र पर्याप्ता इति उच्यते, है ना। हम हिंदी भाषा में दोनों पर हैं, केवल एक पर नहीं है। केवल एक पर नहीं है ऐसा बताने के लिए हम यहाँ क्या बताते हैं, पर्याप्त संबंध ऐसा प्रयोग करते हैं। ये अवच्छेदकता केवले वह्नित्वे नास्ति, मानसीयत्वेपि अस्ति इत्यस्य अर्थः कः? इयम् अवच्छेदकता मानसीयत्वे वह्नित्वे च पर्याप्ता। गृहीतम्? आम् तर्हि अयम् अभावः कीदृशः जातः इत्युक्तौ महानसीयत्व वह्नित्व पर्याप्त अवच्छेदकता निरूपक प्रतियोगिता निरूपकः अभावः। महानसीयत्व वह्नित्व पर्याप्त अवच्छेदकता निरूपिका प्रतियोगिता प्रतियोगिता निरूपकः अभावः। इदं गृहीतम्? आम् आम् अवच्छेदकता निरूपिका प्रतियोगिता भवति, इदं गृहीतम्? आम् वह्निर्नास्ति इत्यत्र तु वह्नित्व पर्याप्त अवच्छेदकता निरूपक प्रतियोगिता निरूपकः अभावः। इदं गृहीतम्? आम् गृहीतम्। एवम्। इतोपि अस्माकं पाठकाले वस्तुतः समयः जातः अस्ति। एनं विषयं श्वः उपपादयामि। अस्तु श्वः उपपादयामि। अत्र एतैः न्यूनवारकपर्याप्तिः इतरवारकपर्याप्तिः एतद् उभयं ज्ञातव्यं भवति। अत्र इतरवारकपर्याप्तिमादाय सा दोषं वारयिष्यति, अतः समयः अपेक्षितः। न श्वः पठिष्यामि, चिन्ता नास्ति। नमस्ते। नमो नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्ण